वन्दे वाराहवक्त्राम् वरमणिमकुटाम् विद्रुमश्रोत्रभूषाम् हाराग्रैवेयतुङ्गस्तनभरनमिताम् पीतकौशेयवस्त्राम् देवीम् दक्षोर्ध्वहस्ते मुसलमथ परम् लाङ्गलम् वा कपालम् वामाभ्याम् धारयन्तीम् कुवलयकलिताम् श्यामलाम् सुप्रसन्ना। ऐं ग्लौं ऐं नमो भगवति वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे।